सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः स्वाहा गौरी स्वाहा गौर्ये इदं नमः गौर्ये स्वाहा गौर्ये इदं नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः स्वाहा गौर्ये स्वाहा गौर्ये इदं नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः स्वाहा गौरी स्वाहा गौर्ये इदं नमः गौर्ये स्वाहा गौर्ये इदं नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः स्वाहा गौर्ये स्वाहा गौर्ये इदं नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः स्वाहा गौरी स्वाहा गौर्ये इदं नमः गौर्ये स्वाहा गौर्ये इदं नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः स्वाहा गौर्ये स्वाहा गौर्ये इदं नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः स्वाहा गौरी स्वाहा गौर्ये इदं नमः गौर्ये स्वाहा गौर्ये इदं नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः स्वाहा गौर्ये स्वाहा गौर्ये इदं नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः स्वाहा गौरी स्वाहा गौर्ये इदं नमः गौर्ये स्वाहा गौर्ये इदं नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः स्वाहा गौर्ये स्वाहा गौर्ये इदं नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो